भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि जाता पराधानां त्वमेव शरणं शिवे। शिवशक्त्या युक्तो यदि भवति शक्तप्रभवितुं न चेदेवं देवो न खलु कुशल स्पन्दितुमपि अधस्त्वामाराध्यां हरिहरविरिजादिभिरपि प्रणतुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयांसं पांसुं तव चरणपङ्गेरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलं वहत्वेनं शौरिः कथमपि सहस्रेण शिरसा हरसंक्षुद्धैन्यं भजति भसितो धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तम्भगमकरन्दस्त्रुदिद्धरि दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रामुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनय भयात् त्रातुं दातुं फलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमभिक्षोभमनयत् स्मरोऽपि त्वां न त्वां रतिनयनलेहेन वपुषा मुनीनामप्रदः प्रभवति मोहाय महतां। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायोधनरदः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गाते लब्ध्वा जगदिदमनं गो विजयते। क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणद शरच्चन्द्रवदना धनुर्बाणान् पाशं श्रेणिमपि दधानां करतलैः पुरस्तादास्तां नः पुरमधिदुराहो पुरुषिका। सुधासिन्धोर्मध्ये सुरविटपि वाडी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरिं महिं मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वादिष्टाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमभिदित्वा कुलपदं सहस्रारे पद्मे सह रहसि पत्या विहरसे। सुधाधारासारीं चरणयुगलान्तर्विकलितै प्रपञ्चं सिञ्चन्ती पुनरपि रसाम्नाय महस्स अवाप्यस्यां भूमिं भुजगनिभमद्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्ठे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरभिमूलप्रकृतिभिः चतुश्चत्वारिंशद्वसुदलकलाश्रत्रिवलयत्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः।